નમસ્કાર મિત્રો ઓમ હમ હનુમતે નમ સર્વ પ્રકારની રક્ષા માટે બધી દિશાઓ દસે દિશામાંથી શ્રી હનુમાનજી આપણી આપણા પરિવારની રક્ષા કરે કોઈ બંધનમાં હોય તો તેમાંથી મુક્તિ મળે તેવું દિવ્ય અને ઉત્તમ સ્તોત્ર જેને કવચ કહેવામાં આવે છે જેવી રીતે કોઈ યોદ્ધા યુદ્ધ માટે જાય અને ત્યારે કવચ ધારણ કરે એવી જ રીતે આ ભવસાગરમાં આવતી કોઈ પણ બાધાઓથી રક્ષણ માટે આ હનુમાનજીનું કવચ સ્તોત્રનો પાઠ સાંભળવામાં આવે તો હનુમાનજી આપણી બધી જ પ્રકારે રક્ષા કરે છે તો આવો આ દિવ્ય સ્તોત્રનો પાઠ કરીએ હનુમત ઓનુમત્વચ વિનિયોગ ઓ શ્રી હનુમત કવચ સ્તોત્ર મંત્ર શ્રી રામચંદ્ર ઋષિ श्रीवीरहनुमान् देवता अनुष्टुप्छन्दः मारुतात्मज इति बीजं शक्ति श्रीरामकिङ्कर इति किलकं मम सर्वरक्षार्थं श्रीहनुमत्कवचपं पाठमहं करिष्ये ध्यानम् माम् ध्याये बालदिवाकरद्युतिनिभं देवारिधरपापहं देवेन्द्रप्रमुखप्रशस्तयशसं दे दीप्यमानं रुचार सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजम् पीताम्बरालङ्कृतम् ॐ हनुमान् पर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षज्ञां पातु सागरपारगः उदीच्या मोध्वः पातु केसरीप्रियनन्दनं अधस्तात् विष्णुभक्तस्तु पातुमध्येतु पावनिः अवन्तरदिश पातु सीताशोकविनाशनां पातु सर्वापद्भ्यो निरन्तरं सुग्रीव सचिव पातु मस्तके वायुनन्दनां भालं पातु महावीरौ भ्रूर्मरम नेत्रे छायापहारी चा प्लगवेशर कपोलर्णमूले तो पातु श्रीरामकंकर नशाग्रमजनीषो नु पातु वक््रम हरीशर वाच रुद्रप्रिय पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल् गुणेष्टिचिबोकं दैत्यपादः पातु कण्ठं तु दैत्याी स्कन्धो पातु सुरार्चितः भुजो पातु महातेजः करोतु चरणायुतः नख नखायुध पातु कुक्षो पातु वक्षो मुद्रापहारी च पार्श्वे पातु भुजायुधः लङ्काभिभञ्जनपातु पृष्ठदेशे निरन्तरम् नाभिं च रामदूतस्तु कटिं पातु नीलाम्बजः गुह्यं पातु महाप्राग्णो स्खतिनी च शिवाप्रियः पुरु च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्के पातु कपि गुल्फो पातु महाबलः अचलोद्धारकपातु पादौ भास्करसन्निवह अङ्गान्यमितसत्वाढ्य पातु पादाङ्गुलिस्तथा सर्वङ्गानि महाशूरः पातु रूमाणि चात्मवान् हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः स एव पुरुष भुक्तिं मुक्तिं च विन्दति एककालम् वा पठन्मासत्रयं पुनः सर्वान् कामान्वाप्नोति ऐश्वर्यं जयमाप्नुयात् मध्यरात्रे जले स्थित्वा सप्तवारं पठति यदि निवारणं। अश्वत्थमूलिर्तवारे स्थित्वा पठति यः पुमान् स पुमान् जयमाप्नोति संग्रामे च स्थलान्तरे यः करे धारयन् नित्यं सर्वान् कामान् अवाप्नुयात् लिखित्वा पूजयेत् यस्तु स शृङ्खला बन्धने यस्तु इमं जपति मानवः तत्क्षणात् मुक्तिमाप्नोति कारागेः तथैव च घुर्जपत्रे लिखित्वा तु बध्नीयात् कण्ठदेशतः सर्वकार्यफलं तेषां सर्वत्र विजयो भवेत् सर्वत्र विजयो भवेत् ॐ इति श्रीहनुमत्कवचं सम्पूर्णम् ॐ नम इति ओम ॐ हनुमते नमः